सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवत महापुराणं तृतीयोस्कन्धः द्वितीयोऽध्यायः। अथ श्रीशुक उवाच इति भागवतः पृष्टः क्षत्रावार्तां प्रियाश्रयां प्रतिवक्तुं न चोत्सेह औत्कण्ठ्यात् स्मारितेश्वरः यः पञ्चहायनो मात्रा प्रातराशाय याचितः तन्नैच्छद्रचयन् यस्य स्पर्यां बाललीलया स कथं सेवया तस्य कालेन जरसंगतः पृष्टो वार्तां प्रतिब्रूयाद् भर्तुः पादौ अनुस्मरन् स मुहूर्तम् अभूतूष्णीं कृष्णाङ्घ्रिसुदया वृषं तीव्रेण भक्तियोगेन निमग्नः साधु निर्वृतः पुलकोद्भिन्न सर्वाङ्गो मुञ्जन्मीलदृशाशुचः पूर्णार्तो लक्षितस्तेन स्नेहप्रस्रसम्प्लुतः शनैक भगवल्लोकात् नृलोकं पुनरागतः विमृज्य नेत्रे विदुरं प्रत्याहूद्धव उत्स्मयन् उद्धव उवाच कृष्णद्युमनिं लोचे कीर्णेष्वजगरेणः किं नु नः कुशलं ब्रूयां गतश्रीषु गृहेष्वहं दुर्भगो बतलोकोऽयं यदवो नितरामपि ये संवसन्तो न विदुः हरिं मीनायिवोडुपम् इङ्गितज्ञाः पुरप्रौढा एकारामाश्च सात्वताः सात्वतां वृषभं सर्वे भूतावासामं सत देवस्य मायया स्पृष्टा ये चान्यदसाधाश्रिताः भ्राम्यते धीर्न तद्वाक्यैः आत्मन्युक्तात्मनोहरो प्रदर्शया तप्ततपसाम् अवितृप्तदृशां नृणाम् आदायान्तरधाज्ञस्तु स्वबिम्बं लोकलोचनं यन्मर्त्यलीलोपयिकं स्वयोग मायाबलं दर्शयता गृहीतं विस्मापनं स्वस्य च सौभगर्तेः परं पदं भूषणभूषणाङ्गम् यद्धर्मसूनोर्भतराजसूये निरीक्ष्य दृक्स्वस्न्ययनं त्रिलोकः कार्त्स्येन चाध्येह गतं विधातुः अर्वाक्सृतौ कौशलम् इत्यमन्यत यस्यानुरागप्लुतः सरासलीलावलोकप्रतिलब्धमानाः व्रजस्त्रियो दृग्भिरनुप्रवृत्त धियो अवतस्तुः किल कृत्य शेषाः वशान्तरूपेष्वितरैः स्वरूपैः अभ्यर्थ्यमानेष्वनुकम्पितात्मा परावरेशो महदंशयुक्तो यजोऽपि जातो भगवान् यथाग्निः मां केदयत्येतदजस्य जन्म विडम्बनं यद्वसुदेवगेः व्रजे च वासोरिभयादिव स्वयं पुराद्व्यवात्सीद्यतनन्तवीर्यः दुनोति चेत् स्मरतो ममैतद् यदागपातावभिवन्द्य पित्रोः ताताम्बकं साधुरुशङ्कितानां प्रसीदतं नो अकृतनिष्कृतीनां को वा मुष्याङ्घ्रिसरोजरेणुं विस्मर्तुं ईशीतपुमान् विजिघ्रन् यो विस्फुरद्भ्रुविटपेन भूमेः भारं कृतान्तेन तिरश्चकार दृष्टा भवद्भिः ननु राजसूये चैद्यस्य कृष्णं द्विषतोऽपि सिद्धिः यां योगिनः संस्पृहयन्ति सम्यग् योगेन कस्तद्विरगं सहेत तथैव चान्ये नरलोकवीरा
याहवे कृष्णमुखारविन्दं नेत्रैः पिबन्तो नयनाभिरामं पार्थास्त्रपूताः पदमापुरस्य स्वयं त्वसाम्यादिशयस्त्र्यधीशः स्वराज्यलक्ष्म्याप्तसमस्तकामः बलिं हरद्भिश्चिरलोकपालैः किरीटकोट्यीढितपादपीठः तत्तस्य कैङ्कर्यमलं वृथान्नो विक्लापयत्यङ्गयद्बुभ्रसेनं तिष्ठन्निषन्नं परमेष्टिदिष्ण्ये न्यपोधयद्धेव निदारयेति अगोबकीयं स्तनकालकूटं जिघांसयापाययधाप्यसाध्वी लेभे गतिं धात्र्युचितां ततोऽन्यं कं वा दयालुं शरणं व्रजेम मन्ये असुरान् भागवतां श्रियधीशे संरम्भमार्गाभिनिविष्टचित्तान् ये संयुगे अक्षक्षतताक्ष्यपुत्रम् अंसे सुनाभायुतमापतन्तम् वसुदेवस्य देवक्यां जातो भोजेन्द्रबन्धने चिकीर्षुर्भगवानस्याः शमजेनापि याचितः ततो नन्दव्रजं यितः पित्रा कंसाद्विबिभ्यता एकादश समास्तत्र गूढार्चिः सबलोऽवसत् परीतो वत्सपैर्वत्सान् चारयन् बह्यरद्विभुः यमुनोपवने कूजत् द्विजसङ्कुलिताङ्घ्रिपे कौमारीं दर्शयंश्चेष्टां प्रेक्षणीयां व्रजौकसां रुदन्निव हसन्मुग्ध बालसिंहावलोकनः स एव गोदनं लक्ष्म्या निकेतं सितको वृषं चारयन् अनुभान् गोपान् रणद्वेनोररिमते प्रयुक्तान् भोजराजेन मायिनः कामरूपिणः लीलया व्यनुधत्तांस्तान् बालः क्रीटनखान् इव विपन्नान् विषपानेन निगृह्य भुजगाधिपम् उत्थाप्यापाययद्घावः तत्तोऽयं प्रकृतिस्थितम् अयाजयद्गोसवेन गोपराजं द्विजोत्तमैः वित्तस्य चोरुभारस्य चिकीर्षन् सद्व्ययं विभुः वर्षधीन्द्रे व्रजः कोपाद् भग्नमानेति विह्वलः गोत्रलीलातपत्रेण त्रातो भद्रानुगृह्णता शरच्च शिखरैर्मृष्टं मानयन् रजनीमुखं गायन् कलपदं रेमे स्त्रीणां मण्डलमण्डनः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे विदुर उद्धव संवादे द्वितीयोऽध्यायः। अथ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।